ओम नमो भगवते वासुदेवाय। द्वितीय अध्याय सांख्य योग। संजय उवाच तम तथा कृपयाविष्टम तत्सु पुण्डाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदन। श्री भगवान उवाच कुतस्त्वा कश्मलमीदं विषमे समुपस्थितम् अनार्जजुष्टम् असर्ग्यम् अकीर्तिकरमर्जुनः क्लेद्भगमास्मगमपार्थ नैतज्जुपपद्यते क्षुद्रं हृदय दौर्बल्यं तक्तोत्तिष्ठ परन्तपो। अर्जुन वाच कथं भीष्मो महं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतिजत्स्यामि पूजार्हा परिसूदन गुरुन् अहत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्षमपीह लोके हत्वार्थकामांस्तु गुरुन् इहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मो कतरन्न गुरीयो यद्वा जयेमो यदि वा न जयेयुः यानि हत्वा न जिजीविषां ते अवस्थिता प्रमुखे धातुराष्ट्रा कर्पण्य दोष अपहत स्वभाव पृच्छामि त्वां धर्म संमूढचेता यश्रेयसन्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापुनुद्यात् यच्छोकमुच्छोषणम् इन्द्रियाणाम् अवाप्य भूमौ असपत्नरिद्धं राज्यं सुराणाम् अपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप नौजस्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रहसन्नेव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्री भगवान उवाच अशोचानन्न शोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून अगताशुंश्च नानुशोचन्ति पाण्डवाः पंडिताः नात्यबाहुं जातु नाशं न त्वग्नेमे जनाधिपः न चैव न भविष्यामो सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहि कौमारं यौवनं जरा तथा देहान्तरो प्राप्ति धीरस्तत्र न मुच्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णो सुख दुःखदा आगमापायिनो अनित्या तांतितिक्षश्च भारत यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ तमो दुःख सुखं धीरं स्वमृतत्वाय कल्पते ना सतो विद्यते भावो ना भावो विद्यते सतः उभयोरपि दृष्टवन्त तनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कुश्चित् कर्तुम् अर्हति अन्तवन्त इमे देहा नित्यशक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्माद् युद्धस्य भारत यायनं व्यक्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते व कदाचित् नायं भूत्वा अभविता बभूय न भूय अजो नित्यो शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं यायनम् अजमव्ययम् कथं सा पुरुषो पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संजाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक
न चैनं क्लेदयन्तापो न शोषयति मारुतो अच्छेद्योऽयम् अदाढ्योऽयम् अक्लेश्य अश्वस्य एव च नित्य सर्वगतस्थानो अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्य अयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुम् अर्हसि अथ चैनं नित्यजातं नित्यमवामन्नसे मृतं तथापि त्वं महाबाहो नैनं शोचितुम् अर्हसि जातस्य हि ध्रुवोर्मृत्यु ध्रुवं जन्मामृतस्य च तस्मादपरिहार्यार्थे न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि वक्तमद्धानि भारत अव्यक्त निधनान्येव तत्र का परिदेवनाम् आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यम् आश्चर्यवच्चैनमन्न शृणोति सुप्तप्येनं वेद न चैव कश्चित् देहि नित्यमबुद्धोऽयं देहि सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्माद्धियुद्धाश्रेय अन्यत् क्षत्रियस्य न विद्यते यदिच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं शूखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययम् सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मंसन्ते त्वं महारथाः येषां च त्वं बहुमतो भूत्या यास्य शिलागमम् अवाच्यवादांश बहून् वदिष्यन्ति तवाश्रिता निन्दन्तो तव सामर्थ्य ततो दुःखोत्तरोन्मुखी यः हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भक्षसे मयिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखो दुःखे समे कृत्वा लाभलाभौ जयाजयौ ततो युद्धाय युज्यस्य नैवं पापम् अवाप्स्यसि नेहाविक्रमनाशस्ति प्रत्यवाय न विद्यते स्वल्पम् अप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि एकेह कुरु नन्दन बहुशाखाय जनन्ताश्च बुद्धय अव्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त विपश्चितः वेदवादरता पार्थ नन्नद अस्तिवादिनो कामात्मनुसर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तया परिषते तथां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्य विषया वेद नित्यैगुण्य भवार्जुन निर्द्वन्द्व नित्यशक्तस्थो निर्योगक्षेम आत्मवान् यावानर्थोदोतानि सर्वतो संक्लुतोदति तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ति मा फलेषु कदाचन मा कर्मफलहेतुर्भू मा ते संगस्तु अकर्मणि योगस्थ कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्धो सिद्ध्यो समो भूत्वा समत्तं योग उच्यते दुरेण झबरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्निच्छ कृपणा फलहेतव बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्मात् योगाय युज्यस्य योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्तां हि फलं त्यक्त्वा मनीषिणः जन्मबन्धो विनिर्मुक्ता पदं गच्छन्तनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति
तदा गन्तासि निर्वेदं श्रोतव्यस्य सुतस्य च। श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधौ अचला बुद्धि तदा योगम अवाप्स्यसि। अर्जुन वाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितोऽधि किं प्रभाषेत किमासीत ब्रजेत किम्। भगवानुवाच स्वजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्ट स्थितो प्रज्ञस्तदोच्यते। दुःखेषु अनुद्विग्नमना सुखेषु विगतस्पृहः वीतराग भयक्रोध स्थितधीर्मुनिरुच्यते। या सर्वत्रानविस्नेहः तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसो वर्जं रसप्यस्य परं दृष्ट्वा निवर्तते। यत तज्जपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः। तानि सर्वाणि संयम्य युक्त्वासितमत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंस संगस्तेषुपजायते संगात् संजायते कामो कामात् क्रोध विजायते क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसज्जासु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावतो शान्ति अशान्तस्य कुतो सुखम्। इन्द्रियाणां हि चरतां जन्मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुर्नाभम् इमां वशी। तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनि। आपूर्यमाणम् अचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे सा शान्तिमाप्नोति न कामकामी। विहाय कामान् यस्सर्वान् पुमांश्चरति निष्पृहः निर्ममो निरहङ्कार सा शान्तिम् अधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमोचति स्थित्वा स्यामन्तकालेऽपि ब्रह्म निर्वाणं ऋच्छति। इति श्रीमहाभारते शतशास्त्रसंहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ओं यदक्षरं परिभ्रष्टं मत्राहीनं च यद्भवेत् पूर्णं भवति तत्सर्वं तत्त्वसारात् सुरेश्वरः। ओं तत्सत् ओं तत्सत् ओं तत्सत्।